अथ पञ्चपञ्चाशः सर्गः। सन्दीप्यमानाम् वित्रस्ताम् त्रस्तरक्षोगणाम् पुरीम् अवेक्ष्य हनुमान् लङ्काम् चिन्तयामास वानरः। तस्याभूत्सु महांस्त्रासः कुत्सा चात्मन्यजायत। लङ्काम् प्रदहता कर्म किम् स्वित्कृतमिदम् मया। धन्याः खलु महात्मानो ये बुद्ध्या कोपमुत्थितम्। निरुन्धन्ति महात्मानो दीप्तमग्निमिवाम्भसा। क्रुद्धः पापम् न कुर्यात् कः क्रुद्धो हन्याद्गुरूनपि। क्रुद्धः परुषया वाचा नरः साधूनधिक्षिपेत्। वाच्या वाच्यम् प्रकुपितो न विजानाति कर्हिचित्। नाकार्यमस्ति क्रुद्धस्य नावाच्यम् विद्यते क्वचित्। यः समुत्पतितम् क्रोधम् क्षमयैव निरस्यति। यथो रगस्त्वचम् जीर्णाम् स वै पुरुष उच्यते। धिगस्तु माम् सुदुर्बुद्धिम् निर्लज्जम् पापकृत्तमम्। अचिन्तयित्वा ताम् सीतामग्निदम् स्वामि घातकम्। यदि दग्धा त्वयम् सर्वा नूनमार्यापि जानकी। दग्धा तेन मया भर्तुर्हतम् कार्यमजानत। यदर्थमयमारम्भस्तत्कार्यमवसादितम्। मया हि दहता लङ्काम् न सीता परिरक्षिता। ईषत्कार्यमिदम् कार्यम् कृतमासीन्न संशयः। तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः। विनष्टा जानकी व्यक्तम् न ह्यदग्धः प्रदृश्यते। लङ्कायाः कश्चिदुद्देशः सर्वा भस्मीकृता पुरी। यदि तद्विहतम् कार्यम् मया प्रज्ञाविपर्ययात् इहैव प्राणसन्न्यासो ममापि ह्यद्य रोचते। किमग्नौ निपताम् यद्य आहोऽस्विद्वणवामुखे। शरीरमिह सत्त्वानाम् दद्मि सागरवासिनाम्। कथम् नु जीवता शक्यो मया द्रष्टुम् हरीश्वरः। तौ वा पुरुषशार्दूलौ कार्यसर्वस्वघातिना। मया खलु तदेवेदम् रोषदोषात् प्रदर्शितम्। प्रथितम् त्रिषु लोकेषु कपित्वमनवस्थितम्। धिगस्तु राजसम्भावमनीशमनवस्थितम्। ईश्वरेणापि यद्रागान्मया सीता न रक्षिता। विनष्टायाम् तु सीतायाम् तावभूवि न शिष्यतः। तयोर्विनाशे सुग्रीवः स बन्धुर्विनशिष्यति। एतदेव वचः श्रुत्वा भरतो भ्रातृवत्सलः। धर्मात्मा सह शत्रुघ्नः कथम् शक्ष्यति जीवितुम्। इक्ष्वाकुवंशे धर्मिष्ठे गते नाशमसंशयम्। भविष्यन्ति प्रजाः सर्वाः शोकसन्तापपीडिताः। तदहम् भाग्यरहितो लुप्तधर्मार्थसङ्ग्रहः। रोषदोषपरीतात्मा व्यक्तम् लोकविनाशनः। इति चिन्तयतस्तस्य निमित्तान्युपपेदिरे। पूर्वमप्युपलब्धानि साक्षात् पुनरचिन्तयत्। अथ वाचारु सर्वाङ्गी रक्षिता स्वेन तेजसा। नन शिष्यति कल्याणी नाग्निरग्नौ प्रवर्तते। न हि धर्मात्मनस्तस्य भार्याममित तेजसः। स्वचरित्राभिगुप्तान् ताम् स्प्रष्टुमर्हति पावकः। नूनम् रामप्रभावेण वैदेह्याः सुकृतेन च। यन्माम् दहनकर्मायम् नादहद्धव्यवाहनः। त्रयाणाम् भरतादीनाम् भ्रातॄणाम् देवता च या। रामस्य च मनः कान्ता सा कथम् विनशिष्यति। यद्वा दहनकर्मायम् सर्वत्र प्रभुरव्ययः। न मे दहति लाङ्गूलम् कथमार्याम् प्रधक्ष्यति। पुनश्चाचिन्तयत्तत्र हनूमान् विस्मितस्तदा। हिरण्यनाभस्य गिरेर्जलमध्ये प्रदर्शनम्। तपसा सत्यवाक्येन अनन्यत्वाच्च भर्तरि। असौ विनिर्दहेदग्न्यम् न तामग्न्यः प्रधक्ष्यति। स तथा चिन्तयंस्तत्र देव्या धर्मपरिग्रहम्। शुश्रावहनुमांस्तत्र चारणानाम् महात्मनाम्। अहो खलु कृतम् कर्म दुर्विगाहम् हनूमता। अग्निम् विसृजता तीक्ष्णम् भीमम् राक्षससद्मनी।
प्रपलायित रक्षस्त्री बाल वृद्ध समाकुला जनकोलाहलाध्माता क्रंदन्ती वाद्रिकंदरैः दग्धेयं नगरी लंका साट्ट प्राकार तोरणा जानकीन च दग्धेति विस्मयोद्भुत एव नः इति शुश्राव हनुमान् वाचं ताममृतोपमा बभूवचास्य मनसो हर्षस्तत्कालसंभवः सनिमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमान् अभवत् प्रीतमानसः ततः कपिः प्राप्त मनोरथार्थस्तामक्षताम् राजसुताम् विदित्वा प्रत्यक्षतस्ताम् पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिम् चकार इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चपञ्चाशः सर्गः।